अभिषेक पूजा जातो अशवर्ष्मज्ञानं वन्दे संवादं सुरवरं वन्दे जगत्कारणं वन्दे नगभूषणं मलदं वन्दे कृष्णापदम् आप्यास क्षीरं शुद्धोदक स्नानम् आपोषामि व्यवस्थानं पूज्ये तदात्मः महेरणा चक्षते योगसेव तमोसः दण्डबिट्मणि विशतीव मात्रः चेदे दण्डबिट्मणि आप शुद्धोदक स्नानं कयामि आपाद अभिषेक नेंडि आप्यास क्षीरं आप्यास स्मेतो स्वमः अर्ष्यं भवावादिशः इहंधदे इति क्षीरेण हवयामि आप्यास क्षीरेण अभिषेक क्षीरेण हवयामि आप्यास सुदर्गम आप्यास सुमेतो स्वमः अर्ष्यं भवावादिशः निहंधदे इति क्षीरेण हवयामि दधिः पेरुगोधा दिक्रावणचमकाशं सुषस्य सर्वेणुकः दधिं दधित् सर्वम् इति दधीमा स्नपयामि दधिनेन स्नपयामि क्षीरेण स्नपयामि दधिः दिक्रावणचमकाशं सुषस्य सर्वेणुकः दधिप्राणः दिं दधित् सर्वम् इति दधिनां स्नपयामि दधिनेन स्नपयामि शुक्रमसि ज्योतिषिति आज्यम् आध्ययन हपयामि बुद्धिः अभिषेक तत्व अभिषेक जगेयः शुक्रमसि ज्योतिषि तेजोसि वचसि आद्यस्य रश्मिभिः इति आध्ययन स्नपयामि आद्यान हपयामि मधुः मधुवारतामा दीर्घाः सिन्धवः माध्योर्नक्षत्रः मधुमदत् सर्वम् इति मधुना स्नपयामि मधुनेन स्नपयामि मधुनेन स्नपयामि मधुवारतामा दीर्घासिन्धवः माध्योर्नक्षत्रः मधुमदत् सर्वम् इति मधूनां स्नपयामि पादुप्यादनसेः चिच्चकराः पादुप्यादनसेः साधुर्णोपावरणः साधुस्नादुः इति चक्करेण स्नपयामि चक्करेण स्नपयामि चक्कराः साधुप्यादनसेः साधुर्णोपा साधुस्नादुः इति चक्करेण स्नपयामि अपनिर्या अपलाश्वाया च पुष्णिः बृहस्पतिर्हृतः स्नानं जन्तुं ब्रह्मसः इति पलोदकेन स्नपयामि पलोदकस्नानोपदिशतु अपनिर्या अपलाश्वाया च पुष्णिः बृहस्पतिर्हृतः स्नानं जन्तुं ब्रह्मसः इति पलोदकस्नानं स्मर्पयामि नमो भगवते रुद्राय शुद्धोदकम् ॐ नमो भगवते रुद्राय नमस्ते रुद्रमन्युवापुतोदर्शवे नमः नमस्ते सुधन्वने बाहुभ्यां मतः ते नमः दासः शुश्रूतः शिवं नभोपते नमः युवासरव्याया तवदयानो रुद्रमुडया याते रुद्रशिवास्तनोरघोरापापकाशिनी तया नस्तनुवासन्तमया गिरिशं ताभ्याकटिः ताभ्यं गिरिशं सहस्ते विवर्षहस्तवे शिवाङ्गे